श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री रंगनाथ पादुका सहस्रे इन्द्रनील पत्तदिः विंशि। हरिणा हरिणीलैश्च प्रतियत्नवतीं सदा अयत्नलभ्य निर्वाणाम् आश्रये मणिपादुकाम्। हरिणा हरिणीलैश्च प्रतियत्नवतीं सदा अयत्नलभ्य निर्वाणाम् आश्रये मणिपादुकाम्। हरिरत्नमरीचयस्तवैते नवनीलीरसनिर्विशेषवर्णाः श्रुतिमूर्धनि शौरिपादरक्षे फलितान् उद्भवभेषजं भवन्ति। अलकैरिव बिम्बितैः श्रुतीनां हरिनीलै सृजसि त्वम् उन्मयूकैः। कमलादयितस्य पादरक्षे करुणो धन्वति शैवलप्ररोहान्। अनघैर्हरिनील पद्धतीनां प्रथमानैर्मणिपादुके मयूखैः। अधरीकुरुषे रसाङ्गपाणेः अमिताम् ऊर्ध्वमवस्थितस्य कान्तिं। चरणावनिभाति सह्यकन्या हरिनीलद्युतिभिस्तवानुविद्धां। वसुदेवसुतस्य रङ्गवृत्तेः यमुनेव स्वयमागता समीपम्। अवधीरितदेवतान्तराणाम् अनघैस्त्वं मणिपादुके मयूखैः। हरिनीलसमुद्भवैर्विधत्से हरिसारूप्यमयत्नतो जनानां। नेत्रेषु पुंसां तव पादरक्षे नीलाश्मभासा निहिताञ्जनेषु। श्रिया समं संश्रितरङ्गकोशो निधि स्वयं व्यक्तिमुपैति नित्यम्। अभङ्गुराम् अच्युतपादरक्षे मान्यां महानीलरुचिं त्वदीयां। निःश्रेयसभारकवाटिकायाः शङ्के समुत्पाटनकुञ्चिकां नः। जीवयति अमृतवर्षिणी प्रजा तावकी धनुजरि पादुके। घोरसंसरणघर्मनाशिनी कालिकेव हरिनीलपद्धतिः। शतमकोपलभङ्गमनोहरा विहरसे मुरमर्दनपादुके। मणिकिरीटगणेषु दिवौकसां मधुकरीव मनोरमपङ्क्तिषु। अन्विच्छतां किमपि तत्त्वमनन्यदृश्यं सम्यक् प्रकाश जननी धृतकृष्णरूपा। पादावनि स्फुरसि वासवरत्नरम्या मध्ये समाधिनयनस्य कनीनिकेव। मातः सलीलमधिगम्य विहारवेलां कान्तिं समुद्वहसि काञ्चन पादुके त्वं। लक्ष्मीकटाक्षरुचिरैर्हरिनीलरत्नैः लावण्यसिन्धुपृषतैरिव रङ्गदाम्नः। क्लृप्तावकुण्ठनविधिर्मणिपादरक्षे नीलांशुकैर्वलविदश्म समुद्भवैस्ते। सङ्गच्छते मुनिजनस्य मतिः समाधौ रात्रौ समस्तजगतां रमणेन लक्ष्म्याः। द्रष्टुं कदाचन पदानि नैव जन्तुः शक्नोति शाश्वतनिधिं निहितं गुहायां। कृष्णानुरूपहरिनीलविशेषदृश्या सिद्धाञ्जनं त्वमसि यस्य न देवि दृष्टेः। प्रत्येमि रङ्गनृपते मणिपादुके त्वां। कृष्णां तदङ्गरुचिभिर्हरिनीलरत्नैः विश्वापराधसहनाय पदं तदीयं विश्वम्भरां भगवतीं समये भजन्तीं मत्वामशीं परिमितां भवती तदन्यां वैकुण्ठपादरसिके मणिपादुके स्वान् अन्ते स्वयं किरणलेपिभिर्इन्द्रनीलैः आशातटेषु ललितान् पदान् वर्णान् वलमतनमनीनां धाम विस्तावकानां मधुरिपुपदरक्षे वासरैरव्यपेता अभिसरणपराणां वल्लवीनां तदासीत् शमितगुरुभयातिः शर्वरी काचिदन्या शतमकमणिभङ्गैरुन्मयूकैर्दिशन्ति शरणमुपगतानां रङ्गनाथेन साम्यं प्रतयसि जगति त्वं पादुके हैतुकानाम् उपनिषत् उपगीतां तत्क्रतु न्यायवार्तां परिचरति विधौ त्वां पादुके रङ्गभर्तुः पदसरसिज भृङ्गै भासुरैरिन्द्रनीलैः प्रकटित यमुनौद्घा भक्तिनम्रस्य शम्भोः परिणमयसि चूडा विष्णुपद्या प्रयागम् पदकिसलय सङ्गात् पादुके पत्रलश्रीः नखमणिभिर् उदारैर्नित्यनिष्पन्न पुष्पा शतमकमणिनीला शौरिलावण्यसिन्धोः निबिडित मतमाला कापि वेलावनि त्वं त्वयि विनिहितमेतत् केऽपि पश्यन्ति मन्दाः शतमकमणिजालं चार्गिणः पादरक्षे वयमिदमिह विद्म प्राणिनां भावुकानां हृदयगृहगुहाभ्यः पीतमन्दं तमिस्रं क्लिप्तश्यामा मणिभिरसितैः कृष्णपक्षेन जुष्टा श्रेयः पुंसां जनयसि गतिं दक्षिणाम् उद्वहन्ति तेनास्माकं प्रतयसि परं पादुके तत्त्वविद्भिः मौलौ दृष्टां निगमवचसां मुक्तिकालाव्यवस्थां सद्भिर्जुष्टा समुदितविदुर्जैत्रयात्रा विनोदेषु आतन्वाना रजनिमनगा इन्द्रनीलांशुजालैः चित्रं ख्याता कुमुदवनतः पादुके पुष्यसि त्वं व्याकोचत्वं विभुतवनिता वक्त्रपङ्गेरुवाणां नित्यं लक्ष्मीनयनरुचिरैशोभिता शक्रनीलैः शालग्रामक्षितिरिव शुभैः शार्गिणो रूपभेदैः साकेतादे समधिकगुणां सम्पदं दर्शयन्ति मुक्तिक्षेत्रं मुनिभिरखिलैः गीयसे पादुके त्वं पादन्यासप्रियसहचरीं पादुके वासगेहात् त्वामारुह्य त्रिचतुरपदं निर्गते रङ्गनाथे अन्तस्निग्धैरसुरमहिला वेणिविक्षेपमित्रैः श्यामच्छायं भवति भवनं शक्रनीलांशुभिस्ते याते बाह्याङ्गणम् अभियतः पादुके रङ्गभर्तुः सञ्चारेषु स्फुरति वितति शक्रनीलप्रभायाः विश्वक्सेन प्रभृतिभिरसौ गृह्यते वेत्रहस्तैः भ्रूविक्षेपस्तव दिविशदां नूनमाह्वानहेतुः। अक्ष्णोरञ्जनकल्पनायवनिकालास्यप्रसूतेर्गतेः। चिद्गङ्गा यमुना मुकुन्द जलतेर्वेलातमालाटवी। कान्ताकुन्तलसन्ततिश्रुतिवधूकं तूरिकालङ्क्रिया। नित्यं रत्नपदावनि स्फुरति ते नीलामणिश्रेणिका। निरन्तरपुरन्दरोपलभुवं द्युतिं तावकीम्। अवैमि मणिपादुके सरणिसङ्गिनीं रङ्गिणः। तदीयनवयौवनद्विरद मल्लघण्टस्थली। गलन्मदञ्जलन् जला बहुलकञ्जलश्यामिकाम्। प्रतीमस्त्वां पादावनि भगवतो रङ्गवसतेः। घनीभूतां नित्यं पदकमलमाध्वी परिणतिम्। स्फुरन्तः पर्यन्ते मदगरिमनिस्पन्दमधुप। प्रसक्तिं यत्रैते विदधति महानीलमणयः। नमतां निजेन्द्रनीलप्रभवेन मुकुन्दपादुके भवति। तमसा निरस्यति तमः कण्डकमिव कण्डकेनेव। नमतां निजेन्द्रनीलप्रभवेन मुकुन्दपादुके भवति। तमसा निरस्यति तमः कण्डकमिव कण्डकेनेव। इति श्रीरङ्गनाथपादुकासहस्रे इन्द्रनीलपद्धतिः विंशि।